हरि ओम नमस्कारः मित्राणि एषा सूचना अस्ति नेशनल संस्कृत यूनिवर्सिटी तिरुपति शिक्षाशास्त्री बीएड ये आवेदनं कृतवन्तः तेषां फास्ट मेरिट लिस्ट नाम फास्ट सिलेक्शन मेरिट लिस्ट आगतवान् अस्ति। पश्यन्तु शक्यं नाम अस्ति वा नास्ति, तथैव एड्मिशन् विषये का सूचना अस्ति तदेव द्रष्टव्यं। पश्यन्तु डेड्लैन् आदौ जून् मासस्य 9 दिनाङ्कतः आरभ्य आन्लैन् माध्यमेन धनदेयं फीस् डिपोजिट् भविष्यति 20 दिनाङ्कपर्यन्तं भविष्यति। तर्हि एड्मिशन् फीस् अपि द्रष्टुं शक्नुवन्ति। अत्र 6000 उल्लेखमस्ति शिक्षाशास्त्री कृते, तथैव MED कृते 200 7,000। तर्हि 7,200 अस्ति एव MED कृते, 6,000 ओन्ली शिक्षाशास्त्री बीएड कृते। लिङ्क् अस्ति, क्लिक् कृत्वा तत्र एव फीस् दातुं शक्नुवन्ति। तथैव सर्टिफिकेट् वेरिफिकेशन् अपि अस्ति जून् मासस्य एव 26, 27, 30 जून्। डिपार्ट्मेण्ट् अस्ति एजुकेशन् डिपार्ट्मेण्ट्। क्लास् विषये सूचना अपि अस्ति। जुलै मासस्य 1 दिनाङ्कतः आरभ्य कक्षा प्रचलिष्यति। तर्हि इतोपि जिज्ञासा अस्ति चेत् अत्र एकाडेमिक् कृते या कापि सूचना अस्ति, नम्बर् अस्ति, काल् कुर्वन्तु। तथैव पेमेण्ट् कृते या कापि समस्या भविष्यति वा जिज्ञासा अस्ति चेत् पेमेण्ट् कृते अपि हेल्प्लैन् अस्ति। हास्टेल् एड्मिशन् कृते अपि हेल्प्लैन् अस्ति, काल् कर्तुं शक्नुवन्ति। पश्यामः मेरिट् लिस्ट् पश्यामः। सर्वेषां कृते अभिनन्दनानि। पश्यन्तु अत्र नाम अस्ति, वेटिङ्ग् लिस्ट् अपि अत्र उल्लेखः अस्ति। यत्र वेटिङ्ग् अस्ति चेत् वेटिङ्ग् अस्ति। मेरिट् पश्यन्तु। तथैव किं किं वेरिफिकेशन् केषां भविष्यति रैट् सैड् उल्लेखमस्ति दक्षिणपार्श्वे वेरिफिकेशन् रिमार्क्स् पश्यन्तु शक्यं किम् अस्ति नास्ति। अतः मित्राणि शक्यं डॉक्युमेंट्स् रेडी कुर्वन्तु, शीघ्रमेव एड्मिशन् भविष्यति। सुविधा अस्ति ऑनलाइन माध्यमेन धनदेयं, तदेव डॉक्युमेंट्स् वेरिफिकेशन् एव तत्र गन्तव्यं तिरुपति। शक्यं नामं पश्यन्तु, अहं डिस्क्रिप्शन् मध्ये लिङ्क् दास्यामि। लिङ्क् माध्यमेन शक्यं नाम अस्ति वा नास्ति एव द्रष्टुं शक्नुवन्ति।